प्रत्ययस्य यत्र असाधारणं रूपं कार्यप्रयोजकं तत्र प्रत्ययलक्षणं भवति इति नियमप्रकल्पनार्थम् इदं सूत्रम् आवश्यकम्, अन्यथा स्थानिवत्सूत्रेणैव सिद्ध्यति इति वदति। तत्र शब्दरत्नकृतापि तस्य समर्थनं कुर्वता उदाहरणानि प्रदर्श्य इत्थम् अयं नियमः अनेन सूत्रेण प्रकल्प्यते इति उक्तमासीत् शब्दरत्नकारेण। इदानीम् अग्रे पुनः नियमः कथं जायते इति तस्य पुनः स्पष्टतां करोति। अग्रे प्रत्ययस्य असाधारणम् इति, प्रत्ययस्य असाधारणं यत्र रूपं प्रयोजकं तदेव कार्यं प्रत्ययलोपे सति भवति इति यः नियमः कल्पितः तत् कथं स नियमः भवति इति चेत् इदं द्वितीयप्रत्ययग्रहणेन लभ्यते इति वदति। इदं स्वरूपं नियमस्य इदं स्वरूपं द्वितीयप्रत्ययग्रहणेन लभ्यते इति। अर्थात् प्रत्ययलोपे प्रत्ययलक्षणं इत्यत्र प्रत्ययशब्दः द्विधा प्रयुक्तः, द्विः प्रयुक्तः। तत्र द्वितीयं यत् प्रत्ययपदम् अस्ति तेन प्रत्ययपदेन अत्र संयमः भवति इति। कथमिति अग्रे किञ्चित् स्पष्टं करिष्यति। तत्र प्रत्ययलोपे स्थानिवत् इत्यनेनैव सिद्ध्यति, अतः प्रत्ययलक्षणमिति पदं किमर्थं तदेव व्यर्थं सत् ज्ञापयति नियमस्य इदं स्वरूपम् इति अग्रे किञ्चित् स्पष्टं करिष्यति। इदानीम् एतावता प्रत्ययलोपे प्रत्ययलक्षणम् इत्यत्र द्वितीयं यत् प्रत्ययपदं तदेव प्रत्ययपदम् इमं नियमं साधयति। यत् प्रत्ययस्य यत्र असाधारणं रूपं कार्यप्रयोजकं तत्रैव प्रत्ययलक्षणं भवति इति। व्यर्थं सत् नियमः प्रकल्पयति। व्यर्थं स्थानिवत्सूत्रेणैव गतार्थे इदं सूत्रं नियमं प्रकल्पयति इति। तत्र कः भागः? द्वितीयः प्रत्ययलोपे प्रत्ययलक्षणम् इत्यत्र प्रत्ययलोपे स्थानिवत् इति कुर्मश्चेदपि कार्यं भवति। अतः द्वितीयप्रत्ययग्रहणम् अत्र अस्य नियमस्य ज्ञापकं भवति इति वदति। इदानीं किञ्चित् विशिष्टं वदति अत्र। प्रत्ययस्य यत्र असाधारणं स्वरूपं कार्यप्रयोजकं तत्रैव प्रत्ययलक्षणं भवति। न तावता इत्थं चिन्तनीयं यत् प्रत्ययस्य विशेष्यत्वं यत्र अस्ति तत्रैव विशेष्यत्वं नाम प्राधान्यं, विशेष्यत्वं नाम प्राधान्यम्। एवं च प्रत्ययस्य यत्र विशेष्यत्वं तत्रैव प्रत्ययलक्षणं भवति इति एवम् अर्थः न चिन्तनीयः। इदानीं नियमस्य स्वरूपं किम् आगतमासीत्? प्रत्ययस्य असाधारणं रूपं यत्र प्रयोजकं कार्यस्य प्रयोजकं तत्र प्रत्ययलक्षणं भवति इति। न तावता प्रत्ययस्य विशेष्यत्वं यत्र अस्ति तत्रैव प्रत्ययलक्षणं भवति इति यथा न चिन्तनीयम्। किमर्थम् इति चेत् यत्र प्रत्ययस्य विशेष्यत्वं तत्रैवेति नियमस्तु न, तथा नियमस्तु न। प्रत्ययस्य असाधारणरूपकथनेन प्रत्ययस्य विशेष्यत्वं यत्र अस्ति तत्रैव अयं नियमः भवति इति तु न वक्तव्यं। तथा सति राजा इत्यादौ पदत्व अनापत्तिः। राजा इत्यत्र पदत्व अनापत्तिः कथम् इति चेत् राजन् स इत्यवस्थायाम् उपधा दीर्घे राजान् स इत्यवस्थायां सुलोपे राजान् इति जायते। इदानीं पदत्वमस्ति, पदत्वं सम्पादनीयं। पदत्वे कृते खलु राजान् इत्यस्य पदान्तत्वं जायते। एवं च तदानीं न लोपः प्रातिपदिकान्तस्य तेन न लोपः कर्तव्यः। पदान्तत्वं कस्य भवति? पदान्तस्य किमुद्दिश्य पदान्तत्वम् इत्युक्ते सुप्तिङ्गन् सुबन्तस्य तिङन्तस्य पदसंज्ञा भवति। किं तत्र केवलं सुपः पदसंज्ञा अस्ति वा? केवलं सुपः पदसंज्ञा अस्ति वा? केवलं तिङः पदसंज्ञा अस्ति वा? समुदायस्य अस्ति। यत्र सुबन्तं भवति
यत्र तिङन्तं भवति तस्य समुदायस्य पदसंज्ञा। यदि प्रत्ययस्य विशेष्यं यत्र प्रत्ययस्य विशेष्यत्वं तत्रैव यदि प्रत्ययलक्षणम् इति उच्येत तदानीम् अत्र पदत्वं न सुमात्रपरम् अपितु सुबन्तपरम् इति कृत्वा अत्र प्रत्ययलक्षणेन सकारः नागच्छेत्। यदि नागच्छति तर्हि पदत्वं न सिद्ध्यति। यदि पदत्वं न सिद्ध्यति तर्हि न लोपः प्रातिपदिकान्तस्य इति न लोपः न स्यात्। अतः यत्र प्रत्ययस्य विशेष्यत्वं तत्रैव प्रत्ययलक्षणं करोति इति तथा निर्बन्धः नास्ति। यत्र प्रत्यय साधारणं प्रत्ययस्य असाधारणं रूपम् अर्थात् प्रत्यय रूपं न स्यात्। तत्स्वरूपं प्रत्यय रूपं प्रत्ययमात्र रूपं स्यात् इति तत्रैव प्रत्ययलक्षणं भवति। अत्रैव अस्माकम् आग्रहः प्रत्ययस्य विशेष्यत्वं यत्र भवति तत्रैव प्रत्ययलक्षणं भवति इति आग्रहः नास्ति। अन्यथा पदत्वविषये क्लेशः भवति। राजान् इत्यादिषु पदत्वाभावात् न लोपः प्रातिपदिकान्तस्य इति न लोपः न स्यात्। अवगतम्? इदानीं नियमस्वरूपं कथम् उक्तं? यत्र प्रत्ययस्य असाधारणं रूपं प्रयोजकं भवति, कार्यस्य प्रयोजकं भवति, तत्रैव प्रत्ययलक्षणं भवति। अर्थात् स धर्मः प्रत्ययमात्रे स्यात्। तादृशधर्म आनयनाय प्रत्ययलक्षणं कल्पनीयम्। प्रत्यय उभयत्र तिष्ठति चेत् तत्र प्रत्ययलक्षणं न भवति इति नियमः आगतः। एवं च प्रत्ययस्य असाधारणं रूपं नाम प्रत्ययस्य विशेष्यत्वम् इति तु न चिन्तनीयम्। असाधारणं नाम अत्र प्रत्ययस्य प्राधान्यमेव भवेत् तत्र यत्र तत्रैव प्रत्ययलक्षणं भवति इति तु तथा न चिन्तनीयम्। यस्मिन् कार्ये प्रत्ययस्यैव प्राधान्यं भवति, प्रत्ययसत्यैव कार्यं भवति। सर्वत्र इदानीं अस्मिन् प्रत्ययपरे एतत् कार्यं भवति इति बहुत्र उच्यते खलु। तत्र प्रत्ययस्य प्राधान्यं भवति। अत्र पदसंज्ञायां प्रत्ययस्य सुपः प्राधान्यं नास्ति। कस्य प्राधान्यमस्ति? समुदायस्य। तदानीम् अत्र प्रत्ययलक्षणं न स्यात् यदि विशेष्यत्वम् अङ्गीक्रियेत। अतः तथा विशेष्यत्व अङ्गीकारे आग्रहः नास्ति, अपितु प्रत्ययस्य असाधारणं रूपं यत्र कार्यप्रयोजकं तत्रैव प्रत्ययलक्षणं भवति इति उच्यते। सुपः आवश्यकता अस्ति खलु। पदसंज्ञा साधनाय सुपः आवश्यकता अस्ति खलु। तत् सुप् कुत्र भवति? तस्मिन् प्रत्ययः भवति वा प्रत्यय इतरे प्रत्यय साधारणं भवति? न भवति खलु। तर्हि अतः प्रत्ययलक्षणं भवति वा न वा? यदि विशेष्यत्वम् अङ्गीक्रियेत तर्हि विशेष्यत्वाङ्गीकारे पदसंज्ञा कस्य भवति? न केवलं सुपः भवति अपितु समुदायस्य भवति। तदानीं प्रत्ययलक्षणं न स्यात्। अवगतम्? इदं द्वितीयप्रत्ययग्रहणेन लभ्यते। यत्र प्रत्ययस्य विशेष्यत्वं तत्रैव इति नियमस्तु न राजा इत्यादौ पदत्व अनापत्तेः। एवं च पदत्व अनापत्तेः नाम पदत्वं न भवति चेत् न लोपोऽपि न भवति, राजा इति रूपमेव न सिद्ध्यति इति आगतम्। अग्रे कोई पठति वा? यद्वा यत्र प्रत्ययः प्राधान्येन तथा पूर्वं किञ्चित् शब्दरत्नमस्ति। यत्र प्रत्ययस्य विशेषत्वं तत्रैव नियमस्तु न राजा इत्यादौ पदत्वनापत्तिः दीर्घो न इति असह लुक् स्थानिवत्वेन असन्तत्वेपि इति शेषः न च अतु साहचर्यात् आश्रयमाण सन्त एव दीर्घः श्रूयमाण सन्त एव दीर्घः इति वाच्यम्। दीर्घो न इति। अतः प्रत्यय
अत्र असन्तत्वं प्रत्यय साधारणमस्ति इति कृत्वा दीर्घो न भवति। कुत्र सुदृशत् प्रासादः इत्यत्र दीर्घो न भवति इति लिङ्गम् आश्रित्य इदानीं भवति वदति दीर्घो न इति। अर्थात् सुदृशत् इत्यत्र दीर्घः न भवति यतोहि असन्तत्वं न प्रत्ययमात्र साधारणधर्मः अपि तु प्रत्ययाप्रत्यय साधारणधर्मः। तत्रैव वदति दीर्घो न इति। असो लुकः अर्थात् सुदृशत् इत्यत्र यः जस् प्रत्यय तस्य लुकि लुकः स्थानिवत्वेन आगच्छति। स्थानिवत्वेन असन्तत्वेपि असन्तत्वम् अस्ति चेदपि तथापि दीर्घः न भवति यतोहि असन्तत्वं प्रत्ययाप्रत्यय साधारणम्। अतः तत्र प्रत्ययलक्षणेन असन्तत्वम् आश्रित्य अत्वसन्तस्य च धातोः इत्यनेन दीर्घं कर्तुं न शक्यते इति। असो लुकः स्थानिवत्वेन असन्तत्वेपि इति शेषः। इदानीं कैश्चिदुच्यते अपरः एवमपि वक्तुं शक्यते किम् अत्वसन्तस्य च धातु इति सूत्रमस्ति। अतु असन्तस्य तत्र दीर्घः भवति। एवं च अतु इत्यत्र यत्र अतु श्रूयते सामान्यतः पश्यामश्चेत् यत्र अतु श्रूयते श्रूयमाण अत्वन्तस्य दीर्घः भवति। धीमत् इत्यादिषु सर्वत्र अतु श्रूयते इति कृत्वा तत्र दीर्घः भवति। इयं च अतु साहचर्येण अस् अपि असन्तस्यापि यत्र असन्तः श्रूयते तत्रैव दीर्घः भवति इति एवं कल्पयितुं शक्यते वा साहचर्येण। तथा सति अत्र अस् न श्रूयते खलु सुदृशति तत्र अस् लुकालुप्तः खलु न श्रूयते इति कृत्वा दीर्घः न भवति इति वक्तुं शक्यते खलु। प्रत्ययलक्षणं न भवति इति कृत्वा दीर्घः न भवति इति कथनापेक्षया इदानीम् अतु श्रूयमाण अत्वन्तस्य यथा दीर्घः तथैव श्रूयमाण असन्तस्य दीर्घः इति वक्तव्यं साहचर्ये। यतोहि अत्वसन्तस्य तत्र साहचर्यम् अस्ति इति कृत्वा यथा अतु विषये श्रूयमाण अत्वन्तस्य दीर्घो भवति इति उच्यते तथैव श्रूयमाण असन्तस्य दीर्घो भवति इति वक्तुं शक्यते। तेन दीर्घः निवारितः भवति खलु इति चेत् अत्र अस् न श्रूयते वा सुदृशति तत्र जसः लुक् जातः न श्रूयते। यदि न श्रूयते अतः अत्र दीर्घो न भवति इति कथयितुं शक्यते वा इति चेत् न च अतु साहचर्यात् श्रूयमाण असन्त एव दीर्घः इति न वाच्यं तद् अनित्यत्वस्यापि अनेन ज्ञापना। तस्य नियमस्य साहचर्य नियमः कः एवं च साहचर्य नियमस्य च अनेन अनित्यत्व ज्ञाप्यते। केन ज्ञाप्यते नियमेन। केन नियमेन यत्र प्रत्ययस्य असाधारणं रूपं तेन नियमेन अस्य न्यायस्यापि अनित्यत्वं ज्ञाप्यते। अस्य न्यायस्यापि अनित्यत्वं ज्ञाप्यते। तेन अनेन न्यायेन अत्र दीर्घं निवारयितुं न शक्यते अपि तु उक्तन्यायेन यः न्यायः अस्माभिः उक्तः कः न्यायः उक्तः यत्र प्रत्ययस्य असाधारणं रूपं कार्यप्रयोजकं तत्रैव भवति प्रत्ययलक्षणम् अत्र नास्ति इति कृत्वा दीर्घो न भवति इति वक्तुं शक्यते। अत्र एतद् उदाहरणमेव प्रमाणम्। सुदृशत् प्रसादः से उदाहरणं न भविष्यति तर्हि अन्यत् किमपि स्यात्। किम् अत्र तेन नियमेन निवारयितुं शक्यते स्म। तथापि तस्य नियमस्य एतत् फलं प्रदर्शितम् इति कृत्वा अनेन फलेन तस्य नियमस्य अनित्यत्वं ज्ञाप्यते। अस्य ज्ञापनस्य प्रत्ययलोपे अस्य ज्ञापनस्य किमपि अन्यत् फलं स्यात्। सुदृशत् प्रसादः इति न स्यात्। सुदृशत् प्रसादः अस्य ज्ञापन अस्य फलं न स्यात्। कस्य फलम् अस्य प्रत्यय इदानीं यदि अनेनैव अन्यत् उदाहरणं किञ्चित् चिन्त्यं भवति अन्यत्र कथं तत्र प्रसक्तिः अस्ति इति किञ्चित् चिन्तनीयं भवति। परन्तु यदि अनेन नियमेनैव अनया साहचर्यनियमेनैव साधयितुं शक्यते स्म
तर्हि अस्य नियमनस्य फलम् एतद् वक्तव्यमिति न वक्तव्यं स्यात्। अनेन उक्तमिति कृत्वा तेन अतः वदति न च अतुः साचर्या श्रूयमाण असन्त एव दीर्घ इति वाच्यं तद् अनित्यत्वस्य अनेन ज्ञापनात्। अनेन नाम अनेन नियमेन यः नियमः अस्माभिः प्रकल्पितः तेन नियमेन अस्य नियमस्यापि साहचर्य नियमस्यापि अनित्यत्वकल्पनं क्रियते। वस्तुतः परिभाषेन्दुशेखरे मन्ये अस्याः अनित्यत्वं न उक्तम्। अत्र यतोहि अस्य उदाहरणत्वेन आगतम् एतदपि समाधानम् आगतमिति कृत्वा शब्दरत्नकारेण व्यवस्था क्रियते यत् ननु तेन नियमेनापि साधयितुं शक्यते खलु इति चेत् नास्ति। तेन नियमेन अस्य न्यायस्यापि अनित्यत्वं कल्प्यते। तेन न्याय अर्थात् प्रत्यलोपे प्रत्ययलक्षणम् इत्यत्र यः नियमः प्रकल्पितः तेन नियमेन साहचर्यपरिभाषायाः अपि अनित्यत्वं कल्प्यते। उदाहरणान्तरं द्रष्टव्यं यत्र तेनैव भवति अनेन न भवति इति व्यर्थं सत् खलु नियामयति अतः तादृशं किञ्चित् उदाहरणं चिन्तनीयं भवति। क्वचित् प्रवर्तते क्वचित् न। अनित्यत्वं नाम क्वचित् प्रवर्तते क्वचित् न प्रवर्तते। कः न अत्र तेन सः नियमः न प्रवृत्तः खलु साहचर्यनियमः न प्रवृत्तः। यदि प्रवृत्तः स्यात् तर्हि यथा श्रूयमाण अत्वन्तस्य दीर्घः तथा श्रूयमाण असन्तस्य दीर्घः अतः अत्र श्रूयमाणः असन्तः नास्ति इति कृत्वा दीर्घः न भवति इति वक्तुं शक्यते स्म खलु। सत्यम्। प्रकृते तु अत्र बाधितः। प्रकृते अनेन नियमेनापि वक्तुं शक्यते। अप्रयोगः बाधः नाम तेन नियमेन सिद्धिः तु अस्ति एव अत्र। तथा यदि नियमः स्वीक्रियते चेत् साहचर्येण श्रूयमाणस्य असन्तस्य सत्त्वे तत्र कार्यं भवति इति कृत्वा तत्र कश्चन बाधः नास्ति। बाधः नास्ति नाम प्रयोगः एव केवलं नाम अस्य इदानीम् आवश्यकता नास्ति अन्येन कार्यं सिद्ध्यति। अदे इदानीम् उभयथापि वक्तुं शक्यते अनेन कार्यं सिद्ध्यति अस्य आवश्यकता नास्ति। केन कार्यं सिद्ध्यते? नाम साहचर्यनियमेन कार्यं सिद्ध्यति। साहचर्यनियमेनापि अत्र दीर्घं निवारयितुं शक्यते स्म। तदेव वदति खलु न तु साहचर्यनियमेनापि श्रूयमाण असन्तस्य दीर्घः भवति अत्र श्रूयमाण असन्तः नास्ति इति कृत्वा दीर्घो न भवति इति साहचर्यनियमेनापि दीर्घ निवारयितुं शक्यते स्म। यदि अनित्यत्वम् उच्येत तर्हि तथा कश्चन अर्थः कर्तव्यः नाम श्रूयमाणस्य असन्तस्य अभावे अपि कदाचित् अश्रूयमाणस्य असन्तस्यापि कुत्रचित् दीर्घः भवति। तदानीं तस्य यदि तेनैव सिद्ध्यति तर्हि तस्य नियमस्य व्यर्थता कल्पनीया भवति। नाम कार्यम् एकम् इति कृत्वा तर्हि तीन वर्ड डालो और मिनी ओवर करोति। तत् सार्थक्यं वक्तुं खलु अयम् उपक्रमः। तदेव तत् सार्थक्यं वक्तुमेव अयम् उपक्रमः आगतः। नो चेत् स्थानिवत् सूत्रेण सिद्धते तत् सूत्रस्य का आवश्यकता स्यात्। अतः आवश्यकतां ज्ञापयन् नियमं प्रकल्पयति। नियमस्य स्वरूपम् इत्थं जातं। यदि तत् इदानीम् एषु स्थलेषु अन्येन केनचित् अपि सिद्ध्यति तर्हि तस्य नियमस्य का गतिः स्यात्? अनित्यः। तर्केण नाम तथा प्रतीयते नाम निष्कर्माणं कञ्चित् दृष्ट्वा नाम आगतं दृष्ट्वा किञ्चित् कार्यं तस्मै दातव्यमिति कृत्वा एकस्य कर्तृकार्यमेव तस्मै कृतम्। एतत्तु किं ज्ञापितं
नियमनेन यत्र प्रत्ययसाधारणं यत्र प्रत्ययस्य असाधारणं रूपं कार्यप्रयोजकं तत्र प्रत्ययलक्षणं भवति इति नियमस्वरूपम्। तेन तस्य सनियमस्वीकारे फलं किं प्रदर्शितं? सुदृशप्रासादः इत्यत्र दीर्घः न भवति इति। यतोहि असन्तत्वम् अस्ति चेदपि तत् प्रत्ययसाधारणम् इति कृत्वा तत्र प्रत्ययलक्षणं न प्रवर्तते, दीर्घो न भवति इति। दीर्घो न भवति इति नियमस्य फलं प्रदर्शितं। कस्य नियमस्य? प्रत्ययसाधारणं, प्रत्ययस्य असाधारणरूपम् इति। इदानीं दीर्घः अन्यथा निवारयितुं शक्यते खलु, अतः तस्य नियमस्य फलं तद् न स्यात् इति चेत् तेन नियमेन अस्य नियमस्य अनित्यत्वं कल्प्यते। तदानीं तस्य नियमस्य सार्थक्यं वक्तुं शक्यते। नो चेत् अनेन नियमेन यदि सिद्ध्यति तर्हि तस्य नियमस्य सार्थक्यं कथं वक्तव्यं? किमिति? अनेन किं कर्तव्यम् इत्युक्ते इदानीं स्थानिवदादेशो इत्यनेन क्रियमाणस्य कार्यस्य एव अत्र पुनः आपत्तिः भवति इति कृत्वा किञ्चित् नियमार्थम् इति उक्तम्। एवं तर्हि तत्रापि एवं वक्तुं शक्यते, नाम किञ्चित् कार्यमस्ति तस्मिन् वदामि। श्रूयमाण असन्तस्यैव दीर्घः भवति इति। श्रूयमाण उभयोः किं कीदृशः नियमः? सामान्यतया यत्र यत्र तद् अत्वसन्तस्य च आधातु किं वक्तुकामः? परन्तु हे राजन् सु इत्यत्र सु इत्यस्य लोपः भवति। अतः यदि अत्र स्थानिवदादेशेन अनुदेशेन आनेतुं न शक्यते, यतोहि अनल्विधौ इति निषेधः भवति। संबुद्धित्वधर्मः स इत्यत्रैव वर्तते। अल् मात्र धर्मः इति कारणात् स्थानिवदादेशेन अनुदेशेन आनेतुं न शक्यते। प्रतिलक्षणमित्यनेनैव आनेयम्। अतः तत्र प्रयोजनं वर्तते एव। कुत्र? हे राजन् इत्यत्र हे राजन् इत्यत्र सु आनेतुं तदेव सम्बुद्ध्यन्तत्वं साधयितुं प्रत्ययलक्षणस्य प्रयोजनमस्ति। यतोहि तत्र स्थानिवद् इति सूत्रेण आनेतुं न शक्यते अल् विधित्वा। अतः तत्र प्रयोजनं प्रत्ययलोपे प्रत्ययलक्षणस्य न शक्यते। एवं तत्रापि प्रत्ययलक्षणं न आगच्छति खलु सूतरि आगच्छति वा न वा? पदत्वं अतः हे राजन् इत्यत्र प्रत्ययलोपे प्रत्ययलक्षणस्य इत्यस्य प्रयोजनम् अस्ति इति वक्तुं शक्यते। तर्हि सहचरिता सचरिता वारयितुं शक्यते चेत् तर्हि नियमस्य अपेक्षा नास्ति इत्यर्थः। नियमस्य अपेक्षा नास्ति इत्यर्थः इति वा? तद् नियमः कथं भवितुम्? नियमः भवति अत्र उदाहरणे
दीर्घवारयितुम् अनेन नियमेनैव सिद्ध्यति, अतः अत्र संयमः तस्य नियमस्य आवश्यकता नास्ति। एतावत्। हे राजन् इत्यादिषु प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य चारितार्थं दृश्यते। सम्बुद्ध्यन्तत्वम् आनेतुं प्रत्ययलक्षणमेव अपेक्षते न वा? तत्र स्थानिवद्भावेन आनेतुं न शक्यते अल् धर्मत्वात्। तदेव सुमात्रतु तदेव सुमात्रवृत्तिधर्मः। संबोधनत्वं सुमात्रवृत्तिधर्मः न शक्यते। एवमेवं समात्रधर्मः नास्ति। समात्रवृत्तिधर्मः न नास्ति नास्ति तद् वक्तुं नास्ति। अस्तु, प्रकृतमनुसरामः किञ्चित्। एवं च तेनैव नियमेन किञ्चित् चिन्तनं कुर्मश्चेत् इतोपि किमपि फलम् आगच्छदेव। न च अतु साहचर्या श्रूयमाण असन्त एव दीर्घ इति वाच्यम्। एवं च तेनैव नियमेन अस्य नियमनस्यापि अनित्यत्वं ज्ञाप्यते, साहचर्यनियमस्यापि अनित्यत्वं ज्ञाप्यते इति एतावता उक्त्वा इदानीम् अग्रे एतावत्पर्यन्तं यदुक्तं तद् भाष्यकाराणाम् आशयम् अङ्गीकृत्य नियमत्वपक्षः अत्र पुरस्कृतः। इदानीं किञ्चित् वार्तिककारस्य आशयम् अङ्गीकृत्य अस्य सूत्रस्य विध्यर्थकत्वं प्रतिपाद्यते। पुनः अन्तिमे तु अस्य सूत्रस्य नियामकत्वमेव वदति, परन्तु कश्चन पक्षः अत्र विध्यर्थकत्वेपि कश्चन पक्षः आगतः। कथम् इति चेत् किञ्चित् मूलं कोऽपि पठतु। यद्वा यत्र प्रत्ययः प्राधान्येन आश्रीयते तत्र अल्विधित्वेपि विध्यर्थम् इदं। तेन अतृणेट् इत्यत्र हलादो पिति सार्वधातुके विहित इं लुप्तेपि तस्मिन् भवति। इदानीं यद्वा अथवा भवतु इत्थं नियमनार्थं मास्तु, इदानीं विध्यर्थमेव इदं सूत्रं भवतु। कथम् इति चेत् स्थाने उदादेश अनल्विधौ इत्यनेन वक्तार्थत्वं वक्तुं न शक्यते। यतोहि अल्विधौ तु स्थानिवद्भावः न भवति। यदि न भवति, यत्र प्रत्ययस्य प्राधान्यमस्ति, यत्र प्रत्ययस्य प्राधान्यम् अल्विधावपि अनेन प्रत्ययलक्षणं क्रियते। यत्र अल्विधा कंडीशन् अस्ति, परन्तु अल्विधावपि प्रत्ययलक्षणं भवति, परन्तु तत्र किं स्यात्? प्रत्ययस्य प्राधान्यं स्यात्। प्रत्ययस्य प्राधान्यं कीदृशं ते अग्रे पुनः स्पष्टीकरिष्यत्येव। प्रत्ययस्य प्राधान्यं यत्र भवति तत्र अल्विधावपि प्रत्ययलक्षणं भवतु इत्येतदर्थम् इदं सूत्रं विध्यर्थकत्वम्। स्थानिवत्सूत्रेण गतार्थत्वं नास्ति। स्थानिवत्सूत्रं तु अल्विधौ न प्रवर्तते, तर्हि अल्विधौ प्रवर्तनार्थम् इदं सूत्रम् आवश्यकं, परन्तु तत्र प्रत्ययस्य प्राधान्यम् अपेक्षते। प्रत्यय यत्र प्राधान्येन उपतिष्ठते तत्रैव अल्विधावपि प्रत्ययलक्षणं साधयति इदं सूत्रम्। यद्वा यत्र प्रत्ययः प्राधान्येन आश्रीयते तत्र अल्विधित्वेपि विध्यर्थम् इदम्। तेन एवं स्वीकारे अतृणेट् इत्यत्र कथं तकारस्य लोपः जातः। तकारस्य लोपः जातः। लोपे कृते इदानीं तृणः इम् इत्यनेन इम् वक्तव्यम्। इमागमः तदर्थं किमपेक्षते? हलादोपिति। एवं च हलादोपिति इत्युक्ते हलादित्वं प्रत्ययः अस्ति खलु। एवं च प्रत्ययस्य प्राधान्यं तत्र अस्ति। प्रत्ययस्य प्राधान्यम् अस्ति इति कृत्वा अनेन सूत्रेण किं भवति? प्रत्ययलक्षणं भवति।
तकारस्य तकारमाश्रित इदानीं तृणः इम् इत्यनेन इमागमे अत्रिणेट् इति रूपं सिद्ध्यति इति अल्विथौ प्राधान्यं यत्र तत्र प्रत्ययलक्षणं साधनाय इदं सूत्रम् आवश्यकम् इति वदति। तेन अत्रिणेट् इत्यादौ हलादोपिति सार्वधातुके विहित इम् लुप्तेपि तस्मिन् भवति। लुप्तेपि तस्मिन् प्रत्ययलक्षणेन इमागमः भवति। वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति तु वर्णप्राधान्यविषयकम्। ननु वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति परिभाषा जागर्ति खलु। यत्र वर्णाश्रयः, यत्र वर्णः आश्रीयते तत्र प्रत्ययलक्षणं नास्ति खलु। अत्र वर्णः आश्रितो वा न वा? हल् वर्णः आश्रितः न वा? एवं च वर्णाश्रितः इति कृत्वा अत्र प्रत्ययलक्षणं न स्यात् खलु इति चेत् इति तु वर्णप्राधान्यविषयकम् इति वदति। सा परिभाषा यत्र वर्णप्राधान्येन भवति, अत्र हल् इत्युक्ते वर्णप्राधान्येन नास्ति, अत्र प्रत्ययस्य प्राधान्यमस्ति खलु। केवलं तस्य उदाहरणं वर्णप्राधान्यं कुत्र अस्ति इति प्रदर्शयति इदानीं। तेन गवेहितं गोहितम् इत्यत्र अव् न वर्णप्राधान्यम् अत्र अस्ति इति कृत्वा प्रत्ययलक्षणं न भवति। वर्णाश्रये प्रत्ययलक्षणमिति निषेधः प्राप्नोति। कथम् इति चेत् गवेहितम् इत्यत्र गोशब्दात् ङे विभक्तौ ङेः लुकि इदानीम् अवादेशः प्रत्ययलक्षणेन यदि एकारः पुनः आगच्छति, एकारः यदि पुनः आगच्छति तदानीं किमुच्यते? न अवादेशः प्राप्तः, तेन अवादेशः प्राप्तः। एवं च अवादेशः किम् आश्रितमस्ति? वर्णाश्रितमस्ति। अवादेशः कदा भवति? अचिपरे। एवं च तत्र वर्णप्राधान्येन अपेक्षते। एवं च वर्णप्राधान्येन अपेक्षते इति कृत्वा तत्र प्रत्ययलक्षणं न भवति। प्रत्ययलक्षणं न भवति इति कृत्वा ङे आगन्तुं न शक्नोति। आगन्तुं न शक्नोति इति अतः अवादेशोऽपि न भवति। अतः वर्णस्य प्राधान्यं यत्र तत्र प्रत्ययलक्षणम्। अत्र पूर्वस्मिन् उदाहरणे अत्रिणेट् इत्यादिषु वर्णस्य प्राधान्यं नास्ति। वर्णस्य प्राधान्यं नास्ति, वर्णप्राधान्यविषयकं विषयः तत्र नास्ति इति कृत्वा तत्र प्रत्ययलक्षणं भवितुम् अर्हति। एवं च इमागमोऽपि भवति। यत्र वर्णस्य प्राधान्येन अङ्गीकारः तत्र तु इयं परिभाषा आगत्य प्रत्ययलक्षणं निषेधति। एवं च गवेहितं गोहितम् इत्यादिषु अवादेशः न भवति। किमर्थम् इत्युक्ते तत्र प्रत्ययलक्षणेन एकारः नागच्छति। एकारः नागच्छति चेत् अवादेशोऽपि न भवति इत्युच्यते। अवगतम्? अच् प्रत्ययत्वं कुत्र अस्ति भो? इत्यत्र अच् प्रत्ययत्वं कथमस्ति? अवादेश प्रत्ययपरे भवति वा? हल् प्रत्ययस्यैव विशेषणत्वेन प्रयुक्तम्। अच् इत्यत्र प्रत्ययस्य विशेषणत्वेन न प्रयुक्तं। तत्र अच् इत्युक्ते यः को विष्णवे, विष्णवे इत्यत्र प्रत्ययः अस्ति, चिन्ता नास्ति। अन्यत्र अवादेशस्थलेषु सर्वत्र प्रत्यय एव भवेत् इति नास्ति। तथा अस्ति वा? अच् वर्णः अस्ति चेदेव तत्र अवादेशः भवति। अतः वर्णस्य प्राधान्यं तत्र अस्ति। वर्णस्य प्राधान्यं तत्र अस्ति। एवं च वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति तु न प्रवर्तते। वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति तु न प्रवर्तते। एवं च प्रत्ययलक्षणं भवति विध्यर्थकत्वस्वीकारेपि। अत्रिणेट् इत्यादिषु प्रत्ययलक्षणं भवति, इमागमोऽपि भवति इति। एवं च अनेन प्रकारेण अल्विधौ यत्र स्थानिवद्भावः न प्रवर्तते, यत्र प्रत्ययस्य प्राधान्यं भवति तत्र इदं सूत्रं विध्यर्थकं भवति इति आगतम्।
अग्रे वर्णाश्रये सा एका एव पठति वा न न अस्य शब्दरत्नम् अपि अस्ति प्राधान्येनेति तत्त्वं च वर्णाविशेषणत्वरूपम् एतच्च स्थानिवत् इत्यनुवृत्त्यैव सिद्धे प्रत्ययलक्षणमित्येतत् सामर्थ्याल्लब्धम् प्राधान्येन इति उक्तम् अर्थात् यत्र प्रत्ययस्य प्राधान्यम् अङ्गीक्रियते तत्रैव अल्विधौ अपि प्रत्ययलक्षणार्थम् इदं सूत्रम् आवश्यकम् इति उक्तम् तदेव लिंगम् आश्रित्य इदानीं तत्त्वं च वर्णाविशेषणत्व रूपम् अर्थात् प्रत्ययः यत्र वर्णस्य विशेषणत्वेन न उपतिष्ठते वर्णस्य विशेषणत्वेन न उपतिष्ठते तत्र तादृशस्थलेषु प्रत्ययलक्षणार्थम् इदं सूत्रम् आवश्यकम् इति तत्त्वं च वर्णाविशेषणत्वरूपम् एतच्च स्थानिवत् इति अनुवृत्त्यैव सिद्धे प्रत्ययलक्षणमित्येतत् सामर्थ्याल्लब्धम् एतत् कथम् आगतम् एतादृशः अर्थः कथम् आगतः अर्थात् वर्णस्य प्राधान्यं यत्र भवति तत्रैव प्रत्ययलक्षणं भवति इति एतादृशः अर्थः कथम् आगतः इति चेत् प्रत्ययलोपे प्रत्ययलक्षणम् इत्यत्र प्रत्ययलोपे इत्यत्र प्रत्ययलक्षणं अनंगीकृत्य अर्थात प्रत्ययलक्षणम् इति पदं मास्तु प्रत्ययलोपे स्थानिवत् इति सूत्रात् स्थानिवत् इति पदम् अनुवर्तते एवं च कथं सूत्रस्वरूपं स्यात् प्रत्ययलोपे स्थानिवत् भवति एवं च प्रत्ययलोपेपि स्थानिवत् भवति इत्युक्ते प्रत्ययनिमित्तकं कार्यं भवति इत्यर्थः खलु प्रत्ययलोपे स्थानिवत् भवति इत्युक्ते प्रत्ययनिमित्तकं कार्यं भवति इत्यर्थः एवं अर्थ स्वीकारे स्थानिवत् पदस्य अनुवृत्त्या एवं अर्थे सिद्धे पुनः सूत्रे प्रत्ययलक्षणम् इति पदं निविष्टम् तत् प्रत्ययलक्षणम् इति पदं किं कीदृशमस्ति यत्र प्रत्ययस्य प्राधान्यं प्रत्ययपदं यतोहि उपात्तं तत्र पुनः स्थानिवत् इति पद अनुवृत्त्या स्थानिवत् इति पद महिम्ना एव तत्र तादृशे अर्थे सिद्धे पुनः सूत्रे प्रत्ययग्रहणं करोति तत् प्रत्ययग्रहणं किं यत्र प्रत्ययस्य प्राधान्यं तत्रैव प्रत्ययलक्षणं करोति इति एवं ज्ञापयितुम् इदं सूत्रम् आवश्यकम् इति तत्त्वं च वर्णाविशेषणत्वरूपम् एतच्च स्थानिवत् इत्यनुवृत्त्यैव सिद्धे प्रत्ययलक्षणमित्येतत् सामर्थ्याल्लब्धम् इमिति एवं च अत्रणेट् इत्यादिषु एवम् अर्थे स्वीकारे अत्रणेट् इत्यादिषु किं भवति मित्रशिः इत्यादौ मित्रं शास्ति पूर्वमस्माभिः दृष्टमासीत् मित्रं शास्ति इत्यादौ शास इदं हलोः न स्यात् इति उक्तमासीत् खलु तत्रापि इदं सूत्रम् अनेन सूत्रेण किं भवति क्विपः आनयनं सम्भवत्येव एवं च शास इदं हलोः इत्यनेन आकारस्य स्थाने इकारः सुखेन सिद्ध्यति एवं च मित्रशिः इत्यपि रूपं सिद्ध्यति एवं च अस्य विधित्वपक्षस्वीकारेपि कुत्र विधित्वस्वीकारः यत्र अल्विधिः अस्ति किञ्च अल्विधौ यत्र प्रत्ययस्य प्राधान्यमस्ति तत्र अनेन सूत्रेण प्रत्ययलक्षणं भवति एवं च यत्र यत्र दोषः प्रकल्पितः कुत्र कुत्र अत्रणेट् इत्यत्र अनन्तरं मित्रशिः इत्यत्र सर्वत्रापि सुखेन सिद्ध्यत्येव इति वदति मित्रशिः इत्यादौ हलादौ किङिति विधीयमानम् इत्त्वं च सिद्ध्यति इत्यपि बोध्यम् वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति वर्णप्राधान्यविषयकम् वर्ण अविशेषणत्व रूपम वर्ण अविशेषणत्व रूपम यत्र वर्णस्य विशेषणत्वेन प्रत्ययः यत्र न स्यात् इत्युक्ते वर्णस्य विशेषणत्वेन यदि प्रत्ययो चेत् तर्हि प्रत्ययस्य प्राधान्यं भवति वा वर्णस्यैव प्राधान्यं भवति खलु अतः यत्र प्रत्यय वर्णस्य विशेषणत्वेन न उपतिष्ठते अपि तु प्रत्ययः विशेषत्वेन उपतिष्ठते तत्रैव अयं नियमः प्रत्ययलक्षणं भवति वर्णस्य अविशेषणत्वेन उपस्थितिः यत्र न
किमिति वर्णस्य विशेषणत्वेन यत्र उपस्थितिः नास्ति इति वा वर्णस्य यत्र अविशेषणत्वे तदेव वर्णस्य अविशेषणत्वं यत्र अस्ति अर्थात् वर्णस्य विशेषणत्वेन तस्य उपस्थितिः न स्यात् वर्णस्य विशेषणत्वेन उपस्थितिः चेत् प्राधान्यं भवति वा प्राधान्यं वर्णस्य तदानीं भवति खलु वर्णाविशेषणत्वेन उपस्थितिः यत्र अर्थात् वर्णस्य विशेष्यत्वं प्रत्ययस्य विशेषणत्वम् इति स्थितिः न स्यात् अपि तु प्रत्ययस्यैव विशेष्यत्वं वर्णस्य विशेषणत्वं स्यात् इति अग्रे वर्णप्राधान्येति वर्णाश्रये नास्ति प्रत्ययलक्षणमिति अनेनैव सिद्ध्यति केन परिभाषा केन अनेन सूत्रेण अनेन कथं सिद्धमिति इदानीं वर्णाश्रये यदा प्रत्ययः विशेष्यं भवति तदा एव प्रत्ययलक्षणम् इत्युक्ते यदा प्रत्ययः अविशेषं भवति तदा प्रत्ययलक्षणं नास्ति इत्येव आगच्छति हाँ यदा प्रत्ययः प्राधान्येन नोपतिष्ठते तदानीं प्रत्ययलक्षणं नागच्छति वर्णाश्रये एवं एवं तस्य फलत्वेनापि वक्तुं शक्यते एवं अग्रे वर्णप्राधान्येति वर्णस्य तत्त्वञ्च प्रत्ययनिरूपितविशेष्यत्वमितराविशेषणत्वञ्च अणयोकारः इत्याद्यर्थके टिड्ढाणै इत्यादौ इगो यणचि इत्यादौ च इदानीं वर्णस्य प्राधान्यम् इति उक्तमासीत् इत्युक्ते वर्णाश्रये नास्ति प्रत्ययलक्षणम् इत्यत्र इति परिभाषा कुत्र प्रवर्तते इति उक्तं यत्र यत्र वर्णप्राधान्यविषयः तत्रैव सा परिभाषा उपतिष्ठति वर्णप्राधान्यं कीदृशमिति सः इदानीं शब्दरत्नकारः वदति वर्णप्राधान्येति वर्णस्य तत्त्वं च प्रत्ययनिरूपितविशेष्यत्वम् इतर अविशेषणत्वं च वर्णस्य प्राधान्यं द्विविधं भवितुमर्हति कथं न प्रत्ययनिरूपितविशेष्यत्वं निरूपितविशेष्यत्वं वर्णस्य तदानीं वर्णस्य प्राधान्यं यथा टिड्ढाण्य इत्यादि सूत्रेषु अण्णन्तात् अकारात् अण्णन्तः अकारः तस्मात् गिब् भवति इति एवम् अर्थकल्पने अणिति प्रत्यय तन्निरूपितविशेष्यत्वं कुत्र अस्ति अकारे अस्ति अस्ति न वा एवं च प्रत्ययनिरूपितविशेष्यत्वं यत्र वर्णे भवति प्रत्ययनिरूपितविशेष्यत्वं यत्र भवति तत्र वर्णस्य किं भवति प्राधान्यमेव भवति एवं च वर्णप्राधान्यम् इत्युक्तौ यत्र प्रत्ययनिरूपितविशेष्यत्वं वर्णे भवति तत्र वर्णस्य प्राधान्यम् इति उदाहरणं वदति वर्णप्राधान्यं नाम तद्विविधम् एकं किं प्रत्ययनिरूपितविशेष्यत्वं प्रत्ययद्वारा यथा अण् प्रत्ययद्वारा अकारः विशिष्यते एवं च अण्णन्तो यः अकारः एवं च कस्य प्राधान्यम् अण् इति प्रत्ययस्य वा अकारस्यैव तर्हि प्रत्ययनिरूपितविशेष्यत्वं यत्र वर्णे भवति तत्र वर्णस्य प्राधान्यम् अपि तु द्वितीयं प्राधान्यं वर्णस्य इतराविशेषणत्वम् अविशेषणत्वम् अर्थात् वर्णः अन्यस्य विशेषणरूपेण न स्यात् तदानीं वर्णस्य प्राधान्यं विशेषणरूपेण भवति चेत् वर्णस्य प्राधान्यं न स्यात् इतराविशेषणत्वरूपम् अपि प्राधान्यं वर्णस्य प्राधान्यं द्विविधम् एकं प्रत्ययनिरूपितविशेष्यत्वम् अपरम् इतराविशेषणत्वरूपम् अवगतम् वर्णाश्रये नास्ति प्रत्ययलक्षणं तत्र अयं प्रसङ्गः आगतः कः प्रसङ्गः यत्र वर्णप्राधान्येन उपतिष्ठते तत्रैव सा परिभाषा प्रवर्तते इति तर्हि वर्णप्राधान्यं कीदृशमिति चेत् यत्र प्रत्ययनिरूपितविशेष्यत्वं वर्णे भवति तत्र वर्णस्य प्राधान्यं भवति इतराविशेषणत्वरूपमपि वर्णस्य प्राधान्यं भवति इति वर्णस्य तत्त्वं च प्रत्ययनिरूपितविशेष्यत्वम् इतराविशेषणत्वम्
अण्यु अकारः इत्याद्यर्थके टिड्ढाण इत्यादौ प्रथमस्य उदाहरणं ददाति प्रत्ययनिरूपित विशेष्यत्वम् अण्यु अकारः अण् प्रत्ययनिरूपित अकारः तत्र उपस्थापितः तेन किं कः अर्थः जातः कस्य प्राधान्यं जातं प्रत्ययस्य वा वर्णस्य वा एवं प्रत्ययनिरूपित विशेष्यत्वम् अकारे आगतम् एवं च इदानीं वर्णस्य प्राधान्यमस्ति एतादृशस्थले सा परिभाषा प्रवर्तते का परिभाषा वर्णाश्रये नास्ति प्रत्ययलक्षणं यतोहि अत्र वर्णस्यैव प्राधान्यं दृश्यते द्वितीयं तु इको यणचि इत्यादौ अचि इति वर्णः उपस्थाप्यते अचि इति कस्यापि विशेषणत्वेन तत्र उपस्थितिः अचः उपस्थितिः तत्र कस्यापि विशेषणत्वेन नास्ति इति कृत्वा तत्रापि अचि इत्युक्ते वर्णानामेव प्राधान्यम् एवं च इतराविशेषणत्वरूपं प्राधान्यं किञ्च प्रत्ययनिरूपित विशेष्यत्वरूप प्राधान्यम् इति एव केनापि कस्यापि अचिति कस्यापि विशेषणरूपेण उपस्थाप्यते वा अत्र इको यणचि इत्यादिषु इतर अविशेषण कस्यापि विशेषणत्वेन तस्य उपस्थितिः नास्ति अचः उपस्थितिः इको यणचि इत्यादिषु अचः उपस्थितिः कस्यापि विशेषणत्वेन उपस्थितिः स्वतन्त्रतया उपस्थितिः तस्य स्वतन्त्रतया तस्य उपस्थितिः अतः तत्र वर्णस्य अचः एव प्राधान्यम् अच्वर्णानामेव प्राधान्यं तत्र अस्ति यदि विशेषणत्वेन उपस्थितिः तर्हि तस्य अप्राधान्यं स्यात् अण्यो अकारः इत्याद्यर्थके टिड्ढाण इत्यादौ इको यणचि इत्यादि एवं च उदाहरणद्वयं प्रदर्शितं वर्णस्य प्राधान्यम् एवम् अङ्गीकर्तव्यम् एवं च यत्र वर्णस्य एतादृशं प्राधान्यं भवति तत्रैव सा परिभाषा उपतिष्ठते अत्र अतृणेट् इत्यादिषु तु तादृशं प्राधान्यं नास्ति इति कृत्वा तत्र सा परिभाषा नोपतिष्ठते तत्र अन्त्यम् उदाहरति तेन इति अत्र उदाहरणं दत्तं खलु तेन गवे हितं गोहितम् इति तत्र वर्णस्य प्राधान्यं द्विविधम् इति उक्तं कीदृशं प्राधान्यं प्रत्ययनिरूपित विशेष्यत्वम् इदानीं द्वितीयं यत् प्राधान्यं वर्णस्य प्राधान्यम् इतरा विशेषणत्वरूपं यत् प्राधान्यं तस्य उदाहरणं गवेहितम् इति मूले मनोरमाकारेण उदाहरणं दत्तं खलु वर्ण प्राधान्यं यत्र भवति तत्रैव सा परिभाषा प्रवर्तते तेन गवेहितं गोहित्यम् इत्यत्र अव् न भवति इति कस्य उदाहरणम् इत्युक्ते ये द्वितीयरूपस्य वर्णप्राधान्यस्य एतद् उदाहरणम् इतरा विशेषणत्वरूपेण तत्र अच् उपतिष्ठते एवं च गोहितम् इत्यत्र गवे गो प्लस् ङे इत्यवस्थायां ङेः लुकि इदानीम् अवादेशं कर्तुं किमपेक्षते अच् अपेक्षते अच् कथम् उपतिष्ठते तत्र स्वतन्त्रतया उपतिष्ठते कस्य विशेषणत्वरूपेण नोपतिष्ठते एवं च तादृशं वर्णप्राधान्यम् अस्ति इति कृत्वा अत्र प्रत्ययलक्षणं न प्रवर्तते वर्णाश्रये प्रत्ययलक्षणं नास्ति इति निषिध्यते एवं च प्रत्ययलक्षणं न प्रवर्तते तेन अवादेशः न भवति अतः गवेहितं गोहितम् इत्यत्र यत् वर्णप्राधान्यं तत् इतरा विशेषणत्वरूपप्राधान्यस्य उदाहरणं भवति इति वदति तत्र अन्त्यम् उदाहरति तेन इति आद्योदाहरणं तु चित्रायां जाता चित्रा इत्यादौ अण्यो अकारः तदन्तादिति विहितो ङि नेति बोध्यम् इदानीम् आद्यस्य उदाहरणं शब्दरत्नकारः प्रदर्शयति वर्णप्राधान्यस्य आद्यं यत् स्वरूपमुक्तं किं स्वरूपमुक्तं प्रत्ययनिरूपित विशेष्यत्वरूपं वर्णप्राधान्यं तस्य उदाहरणं वदति चित्रायां जाता इत्युक्ते चित्रा शब्दात् अण् प्रत्यये कृते जातार्थे अण् प्रत्यये कृते चित्रा इत्यादौ अण् तस्य अणः लुक् भवति एकं वार्तिकं तत्र अस्ति
अणः लुक् भवति। चित्रा रेवती रोहिणीभ्यां स्मरन्ति वा? वार्तिकमेकमस्ति तत्र श्रविष्ठ फाल्गुनी इति सूत्रमस्ति खलु, तस्मिन्नेव सूत्रे एकं वार्तिकमस्ति, चित्रा रेवती रोहिणीभ्यां किमपि एकम् एतेभ्यः अपि अणः लुक् भवति इति। पूर्वस्मिन् सूत्रे नक्षत्राणि उक्तानि, इमानि नक्षत्राणि त्यक्तानि इति कृत्वा तत्र वार्तिककारेण स्त्रियाम् उपसङ्ख्यानम्। चित्रा रोहिणी रेवतीभ्यः रोहिणीभ्यः स्त्रियाम् ततः अपि स्त्रियाम् अणः लुक् भवति इति पूर्वस्मिन् सूत्रे अणः लुक् विहितः, अतः अत्रापि उपसङ्ख्यानम् इति वदति। एवं च चित्रायां जातः इत्यर्थे अणि तस्य अनेन वार्तिकेन लुकि इदानीं चित्रा इति उपतिष्ठते, चित्रा इत्येव अस्ति। इदानीम् अणः अकारमानेतुं न शक्यते, यतोहि अत्र अणः अकारः वर्णप्रधानत्वेन उपतिष्ठते। कथं वर्णप्राधान्यमस्य इति चेत् प्रत्ययनिरूपित प्रथमस्य उदाहरणमेतत्, प्रत्ययनिरूपित विशेष्यत्वम्। अत्र प्रत्यय केन ङिं विधेयमस्ति? टिड्ढाणे सूत्रेण ङिं विधेयमस्ति, अण्णन्तस्य टिड्ढाणे इति सूत्रेण खलु। अतः अर्थः कथम्? अण्यो अकारः। एवं च प्रत्ययनिरूपित यः अण् ततः परस्य अकारस्य ङित् खलु। एवं च प्रत्ययनिरूपित अकारः इत्युक्ते प्रत्ययनिरूपित विशेष्यत्वं वर्णे अस्ति इति कृत्वा एवं स्थितो अत्र प्रत्ययलक्षणे वर्णाश्रये प्रत्ययलक्षणं वर्णाश्रये नास्ति प्रत्ययलक्षणम् इत्येतेन प्रत्ययलक्षणस्य निषेधः भवति। अतः अणः आनयनं कर्तुं न शक्यते इति कृत्वा अत्र पुनः ङेप् न भवति इति उच्यते। कुत्र तत्र बहवः किमिति विशेष्यतया प्रयोगे कः भेदः नाम यदि विशेषणत्वेन अथवा विशेष्यतया प्रयोगः नापि क्रियते चेत् साक्षात् इत्युक्ते अण्णन्तस्य ङिप् स्यात् इति वा? अण्णन्तस्य तत्र एवम् अर्थस्वीकारे तत्र बहवः पक्षाः आगताः। अण्णन्तस्य अकारस्य ङिप् भवति इति अयं पक्षः निष्कर्षतया तत्र आगतः। बहवः पक्षाः तत्र आगताः। एवं च अन्तिमे अयं सिद्धान्तः उपस्थापितः, अण् यः अकारः तस्य ङिप् भवति इति। कथं भवति? तदानीं वर्णस्य प्राधान्यं नास्ति चेत् प्रत्ययलक्षणं भवत्येव। वर्णस्य प्राधान्यं वक्तव्यं खलु। वर्णस्य प्राधान्यं कथमस्ति? प्रत्ययनिरूपित विशेष्यत्वं। तथा सति तु वर्णस्य प्रत्ययस्य प्राधान्यमेव भवति, वर्णस्य प्राधान्यं न भवति। एवं च इदानीं किमागतं? वर्णस्य प्राधान्यविषये द्विधा यदुक्तं, किं? प्रत्ययनिरूपितविशेष्यत्वं, तस्य उदाहरणं चित्रा इत्यादौ ङिप् न भवति इति। एवं च इतरा विशेषणत्वरूपं, तेन पूर्वं यत् उदाहृतं गवेहितम् इत्यादिषु अवादेशो न भवति इति। एवं च वर्णस्य प्राधान्यं यत्र अस्ति तत्रैव प्रत्ययलक्षणं तया परिभाषया निषिध्यते। यत्र वर्णस्य प्राधान्यं नास्ति तत्र तया परिभाषया निषिद्धुं न शक्यते। अग्रे समाप्यते इदानीं। युगपदेव समाप्येव गच्छामः। इतोपि अल्पाः एव विषयाः, अंशः विषयाः सन्ति। कुतः रेस्ट् अपेक्षते? ब्रेक् अपेक्षते वा?
युगपदेव समापयामः। केचन विषयाः सन्ति अस्तु तदपि मम चिन्ता नास्ति, भवतां जामिता न स्यात्। अस्तु न च गोहितमित्यत्र न लुमता इति निषेधः। लुप्तप्रत्ययनिमित्तक अङ्ग उद्देश्यककार्ये एव तेन निषेधात्। इदानीं गोहितमित्यत्र अवादेशः न भवति इति उक्तं। गोहितमित्यत्र अवादेशः न भवति। किमर्थं न भवति? प्रत्ययलक्षणं न भवति। प्रत्ययलक्षणं किमर्थं न भवति? वर्णस्य प्राधान्यमस्ति, वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति निषेधात् तत्र अवादेशः न भवति इति। वस्तुतः एवं वर्णाश्रये नास्ति प्रत्ययलक्षणम् इत्यादिकम् आश्रयणापेक्षया इदानीं गवेहितं यं शङ्का आदावेव कर्तव्या आसीत्। वस्तुतः गवेहितम् इत्यत्र ङेः किं जायते? लुक् जायते खलु। तर्हि लुक् जायते चेत् प्रत्ययलक्षणं कथं भवति? प्रत्यय नलुमताङ्गस्य ओ तद् विचिन्त्य शङ्का न कृता वा? तद् विचिन्त्य शङ्का न कृता, अनित्यत्वं पक्षम् आश्रित्य शङ्का न कृता वा? अनित्यत्वं नाम सुतरां न प्रवर्तते इति न चिन्तनीयं भो, कुत्रचित् कुत्रचित् प्रवर्तते इत्यपि चिन्तनीयम्। अनित्यत्वं नाम सुतरां निषिद्धम् इति तु नास्ति खलु, क्वचित् न प्रवर्तते इति वक्तव्यं लक्ष्यानुसारं। सुतरां न प्रवर्तते इति अर्थः नास्ति अनित्यत्वं नाम। प्रत्ययस्य तु लुक् अस्ति। हाँ, प्रत्ययस्य लुक् अस्ति। प्रत्ययस्य लुक् अस्ति चेत् लुकालुक्तं खलु। तस्य लोपस्य का आवश्यकता? इदानीं कस्य लुक्? ङेः लुक् भवति खलु। सुपो धातु प्रातिपदिको इत्यनेन कस्य लुक् भवति? ङेः। ङेः लुक् अस्ति। एवं च लुक् शब्देन खलु लुप्तः। अतः नलुमताङ्गस्य इति जागर्ति वा न वा? जागर्ति वा न वा? परन्तु समुदायं विनष्टम्, एकारः अवशिष्यते वा तत्र? तस्य हानेन न शक्यते। समुदायस्य लुक् खलु, विभक्तेः लुक् अस्ति। न च गोहितम् इत्यत्र न लुमता इति निषेधः। एवं च वर्णाश्रये इति एवं किमर्थं द्रविडप्राणायामः? एवं च न लुमताङ्गस्य इत्यनेनैव नायाति खलु, अतः अवादेशः न भवति। एवं वक्तुं शक्यते स्म खलु इति चेत् नास्ति। न लुमताङ्गस्य इति तु न प्रवर्तते। किमर्थं न प्रवर्तते? अनित्यत्वादिति न वक्तव्यम्। अनित्यत्वादिति न वक्तव्यम्। अनित्यत्वम् अनित्यत्वं कुत्रापि न प्रवर्तते वा? कुत्रचित् तु प्रवर्त्येत। किमर्थं न प्रवर्तते इति सम्यक् कारणं प्रददाति अत्र। समीचीनम्। अङ्गोद्देशककार्यं यत्र यत्र तत्र नलुमताङ्गस्य प्रवृत्ति। अत्र अङ्गोद्देशकं कार्यमस्ति वा? तदपि समादधाति। तदपि तस्मिन् इति पक्षेपि समादधाति। तस्मिन् इति पक्षेपि समादधाति, चिन्ता नास्ति। एवं च नलुमताङ्गस्य इत्यनेन अवादेशं निषिद्धुं न शक्यते। यतोहि यत्र अङ्गोद्देशकं कार्यं भवति तत्रैव नलुमताङ्गस्य इत्यस्य प्रवृत्तिः। अत्र अवादेशः न अङ्गम् उद्दिश्य प्रवर्तते, अपि तु ओकारम् उद्दिश्य अवादेशः प्रवर्तते इति कृत्वा अत्र नलुमताङ्गस्य इत्यस्य प्रसक्तिः। समुदायम् अङ्गम् उद्दिश्य कार्यं न प्रवर्तते खलु अत्र, अतः अत्र नलुमताङ्गस्य इत्यस्य उपस्थितिः नास्ति। लुप्तप्रत्ययनिमित्तक अङ्गोद्देश्यकार्ये एव तेन निषेधात्। तेन
लुप्तप्रत्ययस्य निमित्तत्वमपि स्यात् अंगोद्देशकं कार्यमपि स्यात्। एतद् उभयं यत्र अस्ति तत्रैव तत् सूत्रं प्रवर्तते। लुप्तप्रत्ययस्य निमित्तत्वमपि स्यात् अंगोद्देशकं कार्यमपि स्यात्। अत्र यत् कार्यं तत् एव अवादेशः यत् कार्यं तत् कार्यम् अंगोद्देशकं नास्ति इति कृत्वा तेन निषिद्धुं न शक्यते। अतएव उत्क्राम इत्यादौ क्रमः परस्मैपदेषु इति दीर्घसिद्धिः। अर्थात् नलुमताङ्गस्य इति सूत्रं कुत्र प्रवर्तते? यत्र लुप्तप्रत्ययस्य निमित्तकत्वं स्यात् किञ्च अंगोद्देश्यकं कार्यं स्यात्। एतत् उभयं यत्र भवति तत्रैव नलुमताङ्गस्य इत्यस्य प्रवृत्तिः। अतएव ततः यदि एकमपि अनुपस्थितं चेत् लुप्तप्रत्यय निमित्तकत्वं वा भवतु अंगोद्देश्यकं कार्यं भवतु एकमपि अनुपस्थितं चेत् तत्र नलुमताङ्गस्य इत्यस्य प्रवृत्तिः न भवति। अतएव उत्क्राम इत्यादौ क्रमः परस्मैपदेषु इति दीर्घसिद्धिः। उत् उपसर्गपूर्वक क्रमधातोः सिपि मध्यमपुरुष एकवचने सिपि तस्य हे इति आदेशः केन हे आदेशे हि आदेशे तदेव उत्क्रम हि अस्ति अतो हेति हेर् लुक् भवति। इदानीं हेर् लुक् भवति शप् अपि भवति लोट् लकार शप् अपि अस्ति एवं च उत्क्रम हे लुक् जातः हे लुक् जातः इति कृत्वा इदानीं क्रमः परस्मैपदेषु इत्यनेन दीर्घः कल्पनीयः। तत्र दीर्घः कर्तव्यः क्रामः इति उपधायाः दीर्घः कर्तव्यः। उपधायाः दीर्घः कदा भवति? तत्र परस्मैपदे शितिपरे परस्मैपद शितिपरे इति। इदानीं हे लुकि अतो हे इत्यनेन हे लुकि शित्परकत्वं तु अस्ति एव परन्तु परस्मैपदत्वम् अस्ति वा? इदानीं शपः परस्मैपदत्वमपि भवति वा? शपः अपि परस्मैपदत्वम् एवं च शित्परकत्वम् अस्ति परन्तु परस्मैपदकत्वं कुतः कथं सम्पादनीयं? हि आश्रित्य एव सम्पादनीयं खलु। तत् प्रत्ययलक्षणेन आगच्छति। प्रत्ययलक्षण हि आगच्छति इति कृत्वा एवं च परस्मैपदपरकत्वमपि अस्ति शित्परकत्वम् अस्ति इति कृत्वा दीर्घः भवति। इदानीं प्रत्ययपरकत्वं कथम् आगच्छति इत्युक्ते नलुमताङ्गस्य इति निषेधः कुत्र प्रवर्तते? उभयमपि उपस्थितं स्यात्। किं प्रत्ययनिमित्तक लुप्तप्रत्ययनिमित्तकत्वमपि स्यात् अंगोद्देशकं कार्यमपि स्यात्। इदानीं लुप्तप्रत्यय निमित्तकत्वं लुप्तकः सः इदानीम् उपस्थितः वा? हे लुक् जातः खलु अतः इदानीम् उपस्थितः नास्ति। यदि उपस्थितः नास्ति तदानीं नलुमताङ्गस्य इत्यस्य प्रसक्तिः नास्ति। यदि नास्ति तर्हि प्रत्ययलोपे प्रत्ययलक्षणेन उपस्थितिः भवति। यदि उपस्थितिः भवति तर्हि परस्मैपदपरकत्वं भवति। शपि शित्वम् अस्ति एव एवं च परस्मैपदपरकत्वं शित्वम् आश्रित्य क्रमः परस्मैपदेषु इत्यनेन दीर्घे कृते उत्क्रामः इति रूपं साधयितुं शक्यते। कथनस्य अयम् अभिप्रायः नलुमताङ्गस्य इति सूत्रं कुत्र प्रवर्तते? यत्र एतद्द्वयम् उपस्थितं स्यात्। किं लुप्तप्रत्यय निमित्तकत्वम् एवं च अंगोद्देशकं कार्यं यत्र अस्ति तत्र नलुमताङ्गस्य इत्यस्य प्रसक्तिः। क्रमः परस्मैपदेषु अत एव उत्क्राम इत्यादौ क्रमः परस्मैपदेषु इति दीर्घसिद्धिः। परस्मैपद पर शिन्निरूपिताङ्गस्य तेन दीर्घः। तेन कस्य दीर्घः विधीयते? परस्मैपद
शिन् निरूपितं यदङ्गं तस्य उपधायाः दीर्घः भवति इति। इदानीं तस्य परस्मैपदी निमित्तत्वमपि अत्र अस्ति। परन्तु तस्य उपस्थितिः नास्ति खलु, लुका लुप्तमस्ति खलु, तत् स्यात् तत्र यस्य निमित्तत्वम् अपेक्षते तस्य उपस्थितिः तत्र स्यात्, तत् नास्ति खलु इदानीम्। अतः न प्रवर्तते तदा प्रत्ययलक्षणं सः आनीयते। नास्ति इति कृत्वा प्रत्ययलक्षणेन परस्मैपदत्वम् आनीयते। एतद् द्वयं यत्र अस्ति तत्र तत् सूत्रम् उपतिष्ठते, उभयोः उपस्थितिः स्यात्। अङ्ग उद्देशकं कार्यमस्ति दीर्घस्य, परन्तु लुप्तप्रत्यय निमित्तकस्य उपस्थितिः नास्ति। शिति परस्मैपदे परे शित्तु अस्ति तत्र, शपः शित्तु अस्ति एव तत्र। किमिति परस्मैपदत्वं कुत्र अस्ति? हि प्रत्यय अस्ति, न शपि। इदानीं सः हि इदानीम् अस्ति वा? हेर् लुक् जातः खलु, तस्य उपस्थितिः अस्ति वा? तदेव, परन्तु यत्र एतत् उभयं भवति तत्रैव नलुमताङ्गस्य उपस्थितिः। कुत्र? न, तथा न, अव्यवहितपरत्वं तथा नियमः न। किम् अस्ति? तदेव अस्ति, तस्य उपस्थितिः अस्ति। तस्य लुक् जातः खलु, हे परस्मैपदपरकत्वं सः नास्ति खलु इदानीं, हे लुक् जातः खलु। अतः यत्र उभयोः उपस्थितिः, लुप्तप्रत्यय निमित्तकत्वस्य उपस्थितिः, अङ्गोद्देश्यकार्यस्य उपस्थितिः, तत्रैव नलुमताङ्गस्य इत्यस्य उपस्थितिः। कस्य? कथं भवति वो? अरे नास्ति खलु, परस्मैपदनिमित्तकत्व प्रत्ययः नास्ति खलु, तस्य लुका लुप्तमस्ति खलु, अतो हे इत्यनेन लुक् जातः खलु। इदानीं क्रमपरस्मैपदेषु इति अङ्गकार्यं न इति वक्तव्यं। क्रमपरस्मैपदेषु इति अङ्गकार्यं न इति वक्तव्यं। किमर्थम् अङ्गकार्यं न वक्तव्यम्? अङ्गकार्यं भवति, नलुमताङ्गस्य इति प्रसक्तिः नास्ति इति कृत्वा प्रत्ययलक्ष इदानीं कुतः नास्ति इति प्रश्नः आगतः। कुतः पूर्वं नलुमता इति निषेधः इति उक्तम्। एवं तस्य कारणं लुप्तप्रत्ययनिमित्तक अङ्गोद्देशकार्यम्, एतद्द्वयमपि स्यात्। अङ्गोद्देशकार्यं न इति उक्तम्। लुप्तप्रत्ययनिमित्तक अङ्गोद्देशकार्यं न इति। एतद्द्वयम्, एतत् निमित्तद्वयमपि नलुमताङ्गस्य एतद् एकम् उद्देश्यं नास्ति इति मनसि धर्तव्यम्। नलुमताङ्गस्य इत्यस्य प्रसक्तिः कुत्र अस्ति? यत्र लुप्तप्रत्ययनिमित्तकत्वमपि स्यात्, अङ्गोद्देशकं कार्यं। तदेव, तदाश्रितमेव लुप्तप्रत्ययनिमित्तकत्वं कस्य? सः अस्ति वा इदानीं? भवतु, तस्य आनयने खलु सः अस्ति इति वक्तुं शक्यते। प्रत्ययलक्षणेन तस्य आनयनं भवति चेदेव खलु परस्मैपदपरकत्वं लभ्यते। तस्य आनयनं यदि नलुमताङ्गस्य प्रवर्तेत तस्य आनयनं सम्भवति वा? तत् न प्रवर्तते खलु, यतोहि लुप्तप्रत्ययनिमित्तकत्वस्य उपस्थितिः नास्ति इति। तस्मात् तद् आनीतव्यम् इदानीं। केन आनीतव्यं? प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन। तदा नलुमताङ्गस्य इति आगच्छति, पश्यति तत् परस्मैपदनिमित्तम् अङ्गकार्यम् अस्ति वा न वा इति।
परन्तु इदानीं तन्निमित्तम् अङ्गकार्यमेव दीर्घः तर्हि अतः नल्वताङ्गस्य प्रवर्तते वर्तते। प्रत्ययलक्षणं यद् आनीतं पुनः निषिध्यते तेन दीर्घः न स्यादिति वा अत्र स्थितिनिमित्तक स्थितिनिमित्तक दीर्घः भवति अतः यद् स्थितिनिमित्तक यद् परस्मैपद परशिन्रूपिताङ्गस्य अतः स्थित् तु अस्ति एव न अतः ननुताङ्गस्य षित् कुतः नास्ति षित् शपः शीत षित् षित् कुतः नास्ति अस्ति एव हा सप् निमित्तक अत्र सप् निमित्तक कार्यं जायते अतः स्थित् इत्यस्य तद् परस्मैपदी निमित्तकम् अपि तु शब्दनिमित्तकं कार्यं भवति इति न तथा कथं भवति इदानीं तर्हि उभयम् उपस्थितं खलु इदानीं शिति परस्मैपदे निमित्तद्वयं वा एकमेव परस्मैपदे परक् सिप् वर्तते चेत् तदानीं हा परस्मैपदे परे षित् भवति चेत् तदानीं दीर्घः भवति एवम् यदि ननुताङ्गस्य इत्यस्य विषयः वक्तुं न शक्यते हा तदेव अत्र अङ्गसंज्ञा स्थित् निमित्तक अङ्गसंज्ञा परन्तु कार्यं कस्य जायते स्थित् निमित्तक कार्यं जायते अतः ननुताङ्गस्य इत्यस्य विषयः वक्तुं न शक्यते किमिति अत्र अङ्गसंज्ञा यद् भवति तत् स्थित् निमित्तक अङ्गसंज्ञा हा और दीर्घः यद् भवति तत् स्थित् निमित्तक दीर्घः न उच्यते तत् स्थिति परे क्रमः इत्यस्य दीर्घः जायते हा नल्मताङ्गस्य इत्यस्य उपस्थितिः कुतो न भवति तर्हि अत्र प्रत्ययलोपे प्रत्ययलक्षणं तस्य प्रत्यय किं इति प्रत्ययस्य आश्रयः क्रियते तस्य स्थानिकभावः क्रियते परन्तु अत्र यद् दीर्घः भवति तत्तु स्थित् निमित्तक दीर्घः केवलं षिन्निमित्तकं षिन्निमित्तकः दीर्घः नास्ति खलु परस्मैपद परशिन्निमित्तकः दीर्घः एतदुभयमपि स्यात् विशेषता तु स्थिते क्रमेर्दीर्घः स्यात् परस्मैपदे पदपरे शिति एवं खलु परस्मैपदपरकः षित् यत्र भवति प्राधान्येन निमित्तं न भवति इति परस्मै हा एवं तर्हि एव प्राधान्येन निमित्तं भवति तर्हि परस्मैपदं न भवति चेदपि भवति वा प्राधान्येन उपस्थितिः षितः इति वा यदि केवलम् अङ्गोद्देश्यं कार्यं भवति चेत् तदा प्रत्ययलोपे न भवति उभयं स्यादिति अतः खलु उक्तं यत्र उभयं भवति तत्र ननुपदाङ्गस्य उपस्थितिः भवति तदानीं प्रत्ययलोपे प्रत्ययलक्षणं न प्रवर्तते इति वक्तव्यम् एवमेवम् अतः केवलम् अङ्गोद्देश्यं कार्यं भवति चेत् मध्यमपुरुषः क्रम इत्युक्ते तु क्रमः परस्मैपदेषु दीर्घो भवति न च दीर्घस्य अत्र काशिकायामेव स्पष्टरीत्या उक्तमस्ति किमिति काशिकायां परस्मैपदेषु इति किम् आक्रमते अशक्यः यः उत्क्राम संक्राम इति हेर्लुके कृते ननुताङ्गस्य इति प्रत्ययलक्षणप्रतिषेधात् दीर्घो न प्राप्नोति न एष दोषः लुमता शब्देन लुप्ते यदङ्गं तस्य कार्ये स प्रतिषेधः एवं न च हौ क्रमिः अङ्गं न च हौ क्रमिः अङ्गं किं तर्हि शपि एवं तदेव तस्यापि तथैव बालमण्डलायापि तथैव अस्ति एवं च तथैव तर्हि अत्र किमस्ति लुप्तप्रत्ययमाश्रित्य अङ्गोद्देशकं कार्यं नास्ति अपि तु किम् आश्रित्य अङ्गकार्यमिति शिन्निमित्तीकृत्य अतः नलुमताङ्गस्य इत्यस्य प्रसक्तिः नास्ति प्रत्ययलक्षणेन उपस्थितिः भवति एवं च परस्मैपदपरे षित् प्रत्ययः अस्ति इति कृत्वा
क्रमः परस्मैपदेषु इति दीर्घः भवति इति वक्तव्यम्। एवम् अंगोद्देश्यं कार्यं नास्ति परञ्च प्रत्यय लुप्तप्रत्ययनिमित्तक अंगोद्देशकं कार्यं नास्ति, अपि तु शिन्निमित्त अंगोद्देशकं कार्यम् अस्ति। क्रमः परस्मैपदेषु इति अग्रे गच्छामः, न समाप्यते नो चेत्। परस्मैपद मूले अपि पश्यामः चेत् किञ्चित् दार्ढ्यं तत्रैव शब्दरत्नकारणं परस्मैपदपरशिन्निरूपिताङ्गस्य इति कार्यमत्र लुप्तप्रत्यय निरूपित अंगोद्देशकं कार्यमेतत् न इति कृत्वा नलुमताङ्गस्य इत्यस्य उपस्थितिः नास्ति। एवञ्च प्रत्ययलक्षणं भवति, एवञ्च परस्मैपदपरशित्वम् अस्ति इति कृत्वा दीर्घोऽपि भवति। तस्मिन् इति न्यासेऽपि इदानीं तर्हि एवं न्यासः क्रियते। कथं न्यासः? न लुमताङ्गस्य अङ्गं मास्तु, अङ्गमस्ति चेत् खलु अङ्गोद्देशके कार्ये एव तत्सूत्रं प्रवर्तते इति उक्तं। मास्तु तस्मिन् इति वक्तव्यं। तस्मिन् यदि न लुम् कः उक्तवान्? भवान् उक्तवान् तर्हि न लुमता तस्मिन् इति सप्तम्यन्तनिर्देशपुरस्सरम् इदानीं कुर्मः। तेन अंगोद्देशककार्ये एव तस्य उपस्थितिः इति वक्तव्यस्य आवश्यकता न भवति खलु इति चेत् तस्मिन् इति न्यासेऽपि लुक् स्थानीभूत प्रत्यय अव्यवहित प्रकृति उद्देशककार्य यत्र भवति तत्रैव उपस्थितिः भवति। एवञ्च लुक् स्थानीभूत अर्थात् गवेहितं गोहितम् इत्यादिषु लुक् स्थानीभूतः कः? ङे। तत् स्थानीभूत प्रत्यय अव्यवहित प्रकृति, अव्यवहित प्रकृति का? गो इति समुदायः, गो इति समुदायः प्रकृति उद्देश्य कार्ये एव प्रवृत्तिः। नलुमताङ्गस्य प्रवृत्तिः कुत्र? यत्र लुक् स्थानीभूतः यः प्रत्ययः तत् अव्यवहितया प्रकृति तदुद्देश्यके कार्ये एव नलुमताङ्गस्य इत्यस्य उपस्थितिः। एवं च अत्र लुक् ङेः लुक् तद् अव्यवहित पूर्व प्रकृतिः का? गो शब्द गवेहितम् इत्यत्र गो। एवं च तदुद्देश्यकं कार्यम् अवादेशः नास्ति इति कृत्वा तस्य उपस्थितिः न भवति। तस्मिन् इति न्यासे न भवति इति कृत्वा एवं च तेन निषिद्धुं न शक्यते। नलुमताङ्गस्य तेन निषिद्धुं न शक्यते। एवं च तथैव नियम यथा नियमः अस्माभिः प्रकल्पितः तेन नियमेनैव निषेधः कर्तव्यः। एवम् इत्थं च गवेहितं गोहितम् इत्यादिषु अबादेशस्य प्रसङ्गः नास्ति इति। यद्वा तस्मिन् इति न्यासेऽपि लुक् स्थानीभूत प्रत्यय अव्यवहित प्रकृति उद्देश्यक कार्ये एव प्रवृत्तिः। कस्य प्रवृत्तिः? नलुमताङ्गस्य इत्यस्य प्रवृत्तिः। यद्वा इत्यादिना उक्तः वार्तिककृत सम्मतः। इदानीम् आदौ नलुम प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य कथं नियम इदं सूत्रं नियमार्थम् इति उक्तम्। अनन्तरं किमुक्तं? यद्वा इति उक्त्वा वार्तिककृत मतम् अत्र उपस्थापितम्। अथ एवमपि अस्य विध्यर्थकत्वमपि स्वीकर्तुं शक्यते इति। कथं विध्यर्थकत्वं स्वीकर्तुं शक्यते? यत्र प्रत्ययः प्राधान्येन अर्थात् अलविधौ यत्र स्थानिवत् आदेश स्थानिवत् सूत्रेण कार्यं कर्तुं न शक्यते तत् यत्र प्रत्ययस्य प्राधान्यं भवति, यत्र प्रत्ययस्य प्राधान्यं भवति तत्र इदं सूत्रं प्रत्ययलक्षणं करोति। अतः तत्र इदं सूत्रं विध्यर्थकत्वम् इति वार्तिककारस्य यत् मतमासीत् तद् मतं यद्वा इत्यनेन उपस्थापितम् अत्र। अतः तत्र तथा स्वारस्यं नास्ति। यद्वा इति एवम् अथवा एवमपि स्वीक्रियताम् इति कृत्वा वार्तिककारस्य आशयः उपस्थापितः। न तावता सः पक्षः एव ज्यायान् इति वक्तुं न शक्यते। तदेव वदति यद्वा इत्यादिना उक्तः वार्तिककृत सम्मतः पक्षः तत्फलानाम् अन्यथा सिद्ध्या भाष्यकृता दूषयित्वा नियमार्थत्व पक्ष उक्तः इति। एवं च
विध्यर्थकत्व स्वीकारे यानि फलानि उक्तानि तानि फलानि भाष्यकारेण अन्यथा उक्तानि एवं च अन्यथा उक्त्वा अस्य विध्यर्थकत्वं नाङ्गीकृतम् एवं च भाष्यकारेण अस्य अनेन किं ज्ञायते यत् अस्य नियमार्थत्वपक्षः एव ज्यायान् भवति इति। आदौ नियमार्थत्वपक्षः उपस्थापितः पुनः वार्तिककारस्य आशयं वदन् अस्य विध्यर्थकत्वमपि प्रतिपादितं। विध्यर्थकत्वे यानि फलानि उक्तानि तानि फलानि अन्यथा संसाध्य अस्य सूत्रस्य नियमार्थकत्वम् उपस्थापितम्। अनेन एतदागतं यत् प्रत्ययलोपे प्रत्ययलक्षणमिति नियमार्थमेव स्थानिवत्सूत्रेणैव गतार्थे पुनः इदं सूत्रम् आरब्धम्। इदं सूत्रं नियमार्थत्वमेव। कीदृशः नियमः? यत्र प्रत्ययस्य असाधारणं रूपं प्रयोजकं तत्रैव प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य प्रवृत्तिः भवति। एवम् इति एतावता प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रमपि समाप्तम्। अतः नियमपक्षः अस्य स्वीकृतः न तु विध्यर्थकत्वम् इति। किञ्चित् अन्तिमे किञ्चिदेव अस्ति। अग्रे कोऽपि पठेत्। प्राचाव्ययत्येपि पठितं तत्तु अवयवानां प्रायेण निर्लिङ्गत्वात् अव्ययीभावस्य क्लीबत्वेपि लिङ्गान्तरभावाच्चोपेक्षितम्। इदानीं कौमुद्यां किमुक्तम्? अस्मत् युष्मत् षट्संज्ञाः त्रिषु स्वरूपाः। अस्मत् शब्दः युष्मत् शब्दः षट्संज्ञकाः शब्दाः त्रिषु लिङ्गेषु स्वरूपाः भवन्ति इति उक्तम्। अत्र क्रमे प्राचीनैः त्रिषु स्वरूपाः इति क्रमे अव्ययानामपि निवेशः कृतः। अर्थात् अव्ययमपि त्रिषु स्वरूपं भवति इति प्राचीनैः अत्र त्रिषु स्वरूपाः इति कथनवेलायाम् अव्ययानामपि निवेशः कृतः। तत्र किञ्चित् मनोरमाकारः वदति अस्मद्युष्मत् षट्संज्ञकाः त्रिषु स्वरूपाः इत्यत्र एतद् लिङ्गम् आश्रित्य मनोरमाकारः वदति अत्र प्राचा अव्यय इत्यपि पठितं तत्तु अव्ययानां प्रायेण निर्लिङ्गत्वात् अव्ययीभावस्य क्लीवत्वेपि लिङ्गान्तरभावाच्च उपेक्षितम् इति। तर्हि प्राचीनैः अव्ययस्यापि निवेशः अत्र कृतः। त्रिषु स्वरूपाः इत्यत्र अव्ययानापि निवेशः कृतः। मूले तु अव्ययानां निवेशः न दृश्यते। किमर्थं न दृश्यते इत्युक्ते तस्य कारणं वदति, तत् समर्थयन् वदति यद् अव्ययानां प्रायेण निर्लिङ्गत्वात् अव्ययं निर्लिङ्गं भवति, तस्य लिङ्गं किमपि न भवति इति कृत्वा त्रिषु स्वरूपाः इति वक्तव्यस्य आवश्यकता नास्ति। लिङ्गमेव नास्ति चेत् त्रिषु स्वरूपाः इति वक्तव्यस्य आवश्यकता एव नास्ति। प्रायेण इत्यस्य किञ्चित् माहात्म्यमस्ति, अग्रे पुनः वदति। एवं च अव्ययानां प्रायेण निर्लिङ्गत्वात् अव्ययीभावस्य क्लीवत्वेपि ननु अव्ययीभावसमासः भवति। अव्ययीभावसमासस्यापि अव्ययत्वमस्ति। अव्ययीभावश्च इत्यनेन अव्ययत्वमस्ति। यदि अव्ययत्वमस्ति तत्र तु नपुंसकत्वं दृश्यते खलु, निर्लिङ्गत्वं कथम् उच्यते भवद्भिः? इदानीम् अव्ययानां निवेशे अनिवेशे किं कारणं प्रदर्शितं? निर्लिङ्गत्वात् इति उक्तं। वस्तुतः अव्ययीभावसमासे अव्ययीभावेन निष्पन्नस्य पदस्य क्लीवत्वं तु उच्यते खलु। तर्हि निर्लिङ्गम् अव्ययम् इति वक्तुं कथं शक्यते? नपुंसकत्वमस्ति एव खलु इति चेत् अव्ययीभावस्य क्लीवत्वेपि लिङ्गान्तराभावात्, यद्यपि तेषां केवलं नपुंसकत्वमेव अस्ति, अन्यत् लिङ्गं तत्र नास्ति इति कृत्वा त्रिषु स्वरूपाः इति वक्तव्यस्य तत्रापि आवश्यकता नास्ति। अतः तेषामपि निवेशः अत्र न कृतः। तत्र शब्दरत्नं कः पठेत्? प्रायेण इति विभक्तिप्रतिरूपकाणां लिङ्गयोगेऽपि त्रिषु सारूप्याभाव इत्याशयः। इदानीं
किमुक्तम् अव्ययानां निर्लिङ्गत्वात् अत्र निवेशः न कृतः। प्राचीनैः यद्यपि अव्ययानामपि निवेशः कृतः त्रिषु स्वरूपाः इत्यत्र प्रायेण निर्लिङ्गत्वात् तेषां निवेशः अत्र न कृतः इति उच्यते। प्रायेण इति कथनेन न सर्वाणि अव्ययानि तथा निर्लिङ्गानि भवन्ति, अपि तु कानिचन अव्ययानि यथा विभक्तिप्रतिरूपकाणि अव्ययानि भवन्ति, विभक्तिप्रतिरूपकाणि विभक्तप्रतिरूपकम् अव्ययं किं भवति जानन्ति वा? उच्चैस् निचैस् इत्यादि। एवं च विभक्तिप्रतिरूपकं यत् अव्ययं विभक्तिप्रतिरूपकाणां लिङ्गयोगेपि तेषां लिङ्गयोगः कदाचित् भवति एव। लिङ्गयोपि त्रिषु सारूप्याभावः, त्रिषु लिङ्गेषु तेषां समानरूपत्वं नास्ति इति कृत्वा तेषामपि निवेशः अत्र न कृतः। एवं च अव्ययानां निवेशः यद्यपि प्राचीनैः अत्र त्रिषु स्वरूपाः इत्यत्र कृतं, तथापि अत्र अव्ययानां निर्लिङ्गत्वात् तेषां निवेशः नास्ति। अव्ययीभावनिष्पन्नस्य अव्ययम् इदानीं त्रिविधम् आगतं, तत् किञ्चित् स्पष्टतया अवगन्तव्यम्। अव्ययं त्रिविधम् आगतं। कीदृशम् अव्ययम्? एकं तु गणे पठितानि अव्ययानि, स्वरादिगणे पठितानि अव्ययानि। अपरम् अव्ययीभावे समासेन निष्पन्नानि अव्ययानि। अपरं विभक्तिप्रतिरूपकाणि अव्ययानि खलु। एवं च अव्ययानां सामान्य अव्ययानि गणे पठितानाम् अव्ययानां तु निर्लिङ्गत्वात् निवेशः नास्ति। अव्ययीभावेन निष्पन्नानाम् अव्ययानां तु केवलं क्लीवत्वेव प्रयोगः अस्ति इति कृत्वा तत्र निवेशः नास्ति। विभक्तिप्रतिरूपकाणां लिङ्गयोगेपि त्रिषु समानरूपता नास्ति इति कृत्वा तेषामपि निवेशः न कृतः इति पृथक् पृथक् कारणम् अत्र प्रदर्शितम्। अतः त्रिषु स्वरूपाः इत्यत्र मूले अर्थात् कौमुद्याम् अव्ययानां निवेशः न कृतः इति। लिङ्गयोगः उच्चैस् इति उच्चैस् नीचैस् इति पुल्लिङ्गे अस्ति इति वक्तुं शक्यते खलु। स्त्रीलिङ्गे अस्ति तत्र तावत् अस्ति तत्र तावत् लिङ्गयोगः कथञ्चित् तावत् भक्तिमर्हति तत्र दृश्यते न। तेन तावत् उच्च इत्यादिकं तु तथा न प्रतिभाति, किन्तु अस्ति इत्यादौ तु प्रतिभाति। अस्ति इति विभक्तिप्रतिरूपकम् अव्ययम्। अस्ति इत्यनेन तावत् कथञ्चित् सत्तादिकम् आदाय अस्ति इति विभक्तिप्रतिरूपकमव्ययं, तेन सत्तारूपः अर्थः बुध्यते। सत्तारूपः अर्थः यः अस्ति, सत्ताप्रातिपदिकार्थः यः भवति सः तावत् पुल्लिङ्गः अपि भवितुमर्हति, स्त्रीलिङ्गोऽपि भवितुमर्हति। प्रथमः प्रयोगः यथा रामेण साकं चेत् तथा रामः अपि पुंस्त्वं भवितुमर्हति। अतः तथा विधात्मकं यदव्ययमस्ति अस्ति इत्यादि तत्र लिङ्गयोगः सम्भवति। अस्ति इत्यादौ लिङ्गयोगः सम्भवति इति प्रतिभाति। तथापि पुनः विचार्य अग्रे किमपि वक्ष्यामि। एवं प्रतिभाति अस्ति इत्यादौ किन्तु अस्ति इत्यादौ अस्ति इति विभक्तिप्रतिरूपकम् अव्ययमस्ति। अहमपि अस्ति। अहम् इति चेत् अस्ति अव्ययं चेत् तस्यापि सम्भवति। अहं कः? अहम् इत्यनेन यदि पुंस्त्वे प्रयोगः तर्हि अहम् इति व्यक्तिप्रतिरूपकस्य अव्ययस्य पुंस्यन्वयः। यदि स्त्री यदि काचित् वर्तते स्त्रीत्वेऽन्वयः। तेन प्रकारेण अस्ति अहम् इत्यादीनि यानि अव्ययानि सन्ति तेषां लिङ्गयोगः भवति।
हाँ मतलब व्यक्ति प्रतिरूपकाणि यानि लभ्यानि तेषां लिङ्गयोगः लिङ्गयोगो भवति भवति महाराज हाँ अस्ति अहम् इत्यादि यानि लभ्यानि त्रिषु लिङ्गस्य रूपं तु समानमेव हाँ तदेव अहमस्ति तथा तथा भवति अस्तु अस्तु अग्रे रूपे तु वैरुप्यं रूपेपि वैरुप्यं न लिङ्गयोगः अस्ति खलु रूपे वैरुप्यं तु न भवति तर्हि रूपे वैरुप्यं न भवति चेत् अत्र त्रिषु लिङ्गेषु समानं भवति त्रिषु सारूप्याभावः इत्यर्थः सारूप्याभावः विभक्ति प्रतिरूपकाणां लिङ्गयोगेऽपि त्रिषु सारूप्याभावः लिङ्गयोगेऽपि त्रिषु सारूप्याभावः सारूप्यं तु अस्ति किञ्चित् चिन्तनीयं लिङ्गयोगः तेषां सम्भवति सारूप्याभावः इति अन्येनैव अर्थः किं भैर्याभ्यां किं दृष्ट्वा माइक मध्ये वदतु वा माइक किम् वक्तव्यं हा एवं बुद्धौ आगच्छति चेत् किमपि वदतु प्रश्नः उत्तरं किम् आगच्छति किमपि लिखितं एवं किमिति कस्मिन् पृष्ठे अस्ति 405 अहं पश्यामि एवम् अग्रे गच्छामः हा अस्तु अयं विषयः हाँ हाँ